गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ननु अव्याकृतं स्वयमेव व्याक्रियते इत्युक्तम्। अदे पुनः पठामि एकंदरे प्रसंगस्य स्मरणाय पुनः पठामि स्मरामि तत् आयतंद। कथमिदानीमुच्यते पर एव आत्मा व्याक्रियते व्याकुर्वन्निह प्रविष्टः इति। तस्य नैष दोषः परस्यापि आत्मनः अव्याकृतजगदात्मत्वेन विवक्षितत्वात्। पर एव आत्मा अत्र विवक्षितं वक्तुमिष्टं। पर एव आत्मा जगदात्मा इति अव्याकृतात्मा इति। अव्याकृतात्मा नाम पृथक् नास्ति। यथा व्याख्यानकाराः अव्याकृतं जगत्तु प्रकृति तत्र सांख्याः प्रकृतिं सर्वथा पृथकेव मन्यन्ते। अतएव सांख्यात् एकं सोपानं सांख्यादपि किञ्चित् समीपमागत्य सांख्यप्रक्रियामेव किञ्चित् परिवर्तनं कृत्वा वेदान्तप्रक्रियात्वेन आदृतः व्याख्यानकारैः। ते उपनिषदं दृष्ट्वा प्रक्रियां न रचयन्ति, भाष्यमपि तत्र उपेक्षन्ते। अत्र पश्य, किन्तु अन्यदर्शनसंस्कारः अधिकः। प्रक्रियां गृहीत्वा किञ्चित् परिवर्त्य वेदान्तत्वेन ग्रहीतुमिच्छन्ति। तत्र क्लेशः अस्ति। अव्याकृत सांख्यानां प्रक्रिया प्रकृति पृथक् अस्ति। अत्र पृथक् या अस्ति प्रकृति तां किञ्चित् समीपमानीय परमात्म अधीनत्वेन अनिर्वचनीयत्वेन परमात्मनः अधीनत्वेन अंगीकुर्वन्ति, अनिर्वचनीयत्वेन अंगीकुर्वन्ति, न तु अध्यस्थं। पश्य अतएव ज्ञानं किम् अपनयति? ते मन्यन्ते अविद्याम् अपनयति न वा? अविद्या इत्युक्ते अव्यक्तं। ज्ञानम् अव्यक्तं नाशयति किम्? अव्यक्तं किम्? प्रपञ्चस्य सृष्टेः पूर्वतनरूपं तत् नामरूपयोः अव्यक्तमात्रत्वेन ज्ञानं कथं नाशयति इति अस्माकम् आक्षेपः। ज्ञानेन बाध्यते केवलं, न तु नाश्यते। ज्ञानं दहति इत्युक्ते ज्ञानं न दहति। ज्ञानं तस्य मिथ्यात्वं प्रतिपादयति, तस्य यथावत् स्वरूपं प्रतिपादयति। ज्ञानं तु प्रकाशयति। यत् तस्य वास्तविकं रूपं तदुपदिशति, तत् प्रकाशयति। यदि कल्पितं चेत् कल्पितं ब्रूते। वस्तुतः ब्रह्मणि नास्ति, ब्रह्मणि कल्पितमेव इति कल्पितत्वं प्रकाशयति, तस्य नाशनं न करोति। ते मन्यन्ते तस्य नाशनमिति। ಇದೇನಪ್ಪ ಪಕ್ಷಿಣಃ ಹೊರಗೆ ಒಳಗೆ ರೂಮ್ಗೆ ಬಂದಿದೆ ಅಂದ್ಕೊಳ್ತಾ ಇದ್ದೀನಿ. ಅಸ್ತು ಅತ್ರ ತತ್ ಅವ್ಯಾಕೃತಮೇವ ಬ್ರಹ್ಮ. ಅವ್ಯಾಕೃತಂ ಬ್ರಹ್ಮ ಇತ್ಯುಕ್ತೆ ಬ್ರಹ್ಮೈವ ಅಧ್ಯಸ್ಥನಾಮರೂಪದೃಷ್ಟ್ಯಾ ಅವ್ಯಾಕೃತमुच्यते. किमर्थं? ब्रह्मैव अभिन्ननिमित्त उपादानकारणं, ಅಂದರೆ ಜಗತ್ ಸೃಷ್ಟೇಃ ಅಧಿಷ್ಠಾನಭೂತಂ ಬ್ರಹ್ಮ. ಅತ್ರ ಲೌಕಿಕಾಃ ಪೃಚ್ಛन्ति ಬ್ರಹ್ಮ ಏಕಮೇವ ಅದ್ವಿತೀಯಂ. ಬ್ರಹ್ಮಸೂತ್ರೆ ಪಂಚಮಾಧಿಕರಣೆ ಏಕ್ಷತ್ಯಧಿಕರಣೆ ಏತತ್ ವಿಸ್ತರೇಣ ಪ್ರತಿಪಾದಿತಂ. ಕಥಂ ಬ್ರಹ್ಮ ಏಕಮೇವ ಜಗತ್ಕಾರಣಂ ಭವಿತುಮರ್ಹತಿ? ಬ್ರಹ್ಮ ತು ನಿರ್ಗುಣಂ.
इति एतेषां सर्वेषाम् आक्षेपः ब्रह्मणः सर्वज्ञत्वात् सर्वशक्तिमत्वात् ब्रह्म सर्वमपि भवितुम् अर्हति। जगत्सृष्टेः ते पृच्छन्ति ब्रह्मासि यथा पूर्वपक्षिणः सांख्याः पृच्छन्ति तथैव अस्मत् व्याख्यानकाराः अपि पृच्छन्ति। सांख्याः पृच्छन्ति ब्रह्मनिर्गुणं, तत्र ईक्षत्यधिकरणे ब्रह्मसूत्रे सांख्याः पृच्छन्ति ब्रह्मनिर्गुणं निराकारम्, అంటే క్రియా నాస్తి జ్ఞానం నాస్తి సర్వం చిన్మాత్రం, అంటే సంకల్పో నాస్తి క్రియా నాస్తి శరీర ఆకారో నాస్తి కథం స సృష్టुं సమర్థः। సృజనాయ గుణాः అపేక్షితాः, సంకల్పः శక్తిరపేక్షిత, క్రియా అపేక్షిత, శక్తిరపేక్షిత, క్రియా అపేక్షిత, ఏతత్ సర్వం నిర్గుణబ్రహ్మణే కథం భవంతి। अत एव ब्रह्म स्रष्टुं न समर्थः, ब्रह्म सृष्टिकारणं न भवति। किन्तु कारणत्वाय अपेक्षित सर्वेपि गुणाः धर्माः, सर्वेपि गुणधर्माः प्रकृतौ विद्यन्ते, प्रकृति समर्थः, अत एव प्रकृतिरेव सृष्टिकर्त्री भवति इति सांख्यानां प्रक्रिया। इक व्याख्यानकारैः किमुच्यते, ब्रह्म प्रकृतौ सत्यं ब्रह्म निर्गुणत्वात् स्रष्टुं न शक्नोति। सी पश्य नोडि, ई फस्ट स्टेप नल्ले प्रथम प्रयासे एव प्रथम प्रयत्ने एव कथं वेदांत प्रक्रियां शिथिलीकुर्वन्ति, डैल्यूट इट। ब्रह्मणः निर्गुणत्वात् सृष्टिं कर्तुं न शक्नोति। पश्य अंदरे श्रुति उपदिशति निर्गुणं ब्रह्मैव जगत्कारणमिति, न निर्गुणं ब्रह्म जगत्कारणं भवितुं नार्हति। सी एतेषां प्रक्रिया। अत एव ब्रह्मणि यत् सांख्यैरुच्यते सगुणं भवेत्, सगुणम् इत्युक्ते गुणवान् भवेत्, शक्तिमान् भवेत्, क्रियावान् भवेत्, संकल्पवान् भवेत्, एतादृशगुणयुक्तः एव सृष्टिकर्तुं शक्नोति। निर्गुणं ब्रह्म कथं शक्नोति? अत एव ब्रह्मणि एतत् सर्वं मायया सिद्ध्यन्ति। मायायुक्तं ब्रह्म, मायोपाधिकं ब्रह्म, उपाधि समेतं ब्रह्म, प्रकृति समेतं ब्रह्मैव एतत् सर्वं कर्तुं शक्नोति। पश्य, सांख्याः प्रकृतिं पृथक् स्थापयित्वा ब्रह्मणि कारणत्व अयोग्यतां प्रतिपादयन्ति। तत् कारणत्व योग्यतां कारणत्व सामर्थ्यं प्रकृतौ साधयन्ति। प्रकृतौ कारणत्व सामर्थ्यं साधयन्ति, ब्रह्मणि तन्नास्ति इति ब्रह्मणः अयोग्यतां प्रकटयन्ति। सृष्टिकर्तरि सृष्टि कारणत्वाय अयोग्यः। एतां सांख्यप्रक्रियां किञ्चित् परिवर्त्य किं मन्यन्ते, कथं ब्रुवन्ति, तत् प्रकृति ब्रह्माधीना। एतत् परिवर्तनं सांख्यापेक्षया। प्रकृति ब्रह्माधीना, अनिर्वचनीया, स्वतन्त्रसत्ता नास्ति। प्रकृतेः स्वतन्त्रसत्ता नास्ति, किन्तु अधीनसत्ता अस्ति। पश्य, अधीनसत्ता, ब्रह्म अधीनसत्ता। पश्य, ब्रह्म अधीनसत्ताम् अङ्गीकुर्वन्ति। अस्ति किन्तु ब्रह्माधीना। सा प्रकृतिः तां प्रकृतिम् उपादाय निर्गुणोऽपि ब्रह्म सगुणो भवति। सगुण इत्युक्ते सर्वगुणयुक्तः, सृष्ट्यर्थम् अपेक्षित सर्वगुणधर्मयुक्तो भवति। तदा सृष्ट्यर्थं योग्यो भवति। मायोपाधिक सगुण ब्रह्मैव सृष्टिकर्ता। अत्र भाष्यप्रक्रिया का अस्ति? ब्रह्मणि माया नाम पृथक् तत्वं मीन्स् सम् प्रिन्सिपल्, सम् ऐडिया, सम् कैटेगरी। पृथक् तत्वं ब्रह्माधीनमिति न, ब्रह्मैव मायात्वेन कल्प्यते। पश्य, विवक्षा जगद्दृष्ट्या ब्रह्मैव मायात्वेन उच्यते,
माया समेतत्वेन उच्यते। तत्र माया नाम किञ्चित् नास्ति, ब्रह्मैव सर्वं। ब्रह्मैव माया, ब्रह्मैव गुणाः, ब्रह्मैव शक्तिः, ब्रह्मैव संकल्पः, ब्रह्मैव क्रिया। इदुकंटे सृष्ट्यर्थं व्यावहारिकदृष्ट्या यद्यद् अपेक्षमिव भाति, सृष्ट्यर्थं जगद्दृष्ट्या यद्यद् अपेक्षितमिव भाति तत्सर्वं ब्रह्मैव। कथं ब्रह्मणि? ब्रह्मैव सर्वम् अद्वितीयत्वात्। जगद्दृष्ट्या कारणमुच्यते, स्वदृष्ट्या अद्वितीयं ब्रह्मैव, तावदेव। सी तदेकमेव ब्रह्म जगद्दृष्ट्या कारणमुच्यते, स्वदृष्ट्या द्वैतं ब्रह्मैव। केवलं विवक्षाभेदादेव सृष्टि कारणत्वं, विवक्षाभेदात् कारणत्वं। व्याख्यानकाराः किं मन्यन्ते? निर्गुणं ब्रह्म एकं ब्रह्म, मायोपाधिकं सगुणं ब्रह्म इति ततः अधस्तनं ब्रह्म अपरं ब्रह्म, तत् अपरं ब्रह्म जगत् सृजति, निर्गुणं ब्रह्म पृथक् तिष्ठति। तत्र ब्रह्मद्वयं प्रतिपादयन्ति। शाङ्करप्रक्रियायां तत्र ब्रह्मद्वयं नास्ति, दृष्टिद्वयम् एकस्यैव ब्रह्मणः। भेदः अवगतः? एकस्यैव ब्रह्मणः दृष्टिभेदः अथवा विवक्षाभेदः। जगद्दृष्ट्या स एव सगुणं, स एव सगुणम् इत्युक्ते स एव सर्वकारणत्वगुणोपेतं। तत् जगद्दृष्ट्या, स्वदृष्ट्या तु स्वयम् अद्वैतं ब्रह्म। तत्र ब्रह्म दृष्टिभेदादेव एकमेव ब्रह्म उभयमप्युच्यते, दृष्टिभेदात्। तत्र ब्रह्मद्वयं नास्ति, उपरितन ब्रह्म अधस्तन ब्रह्म, परब्रह्म अपरब्रह्म इति ब्रह्मद्वयं नास्ति। व्याख्यानकाराः ब्रह्मद्वयं कुर्वन्ति। सोपाधिकम् एकं ब्रह्म, उपाधिरहितम् अन्यत् ब्रह्म। तर्हि सृष्टिकर्ता कः? तथा ब्रह्मद्वयं क्रियते चेत्, कल्प्यते चेत्, निर्गुणं ब्रह्म सगुणं ब्रह्म इति पृथक् कल्प्यते चेत् सगुणं ब्रह्मैव सृष्टिकारणं। तर्हि निर्गुणं ब्रह्मणः स्थानं किं? न, सृष्टिं न करोति। तदा किं भवति? सृष्टिप्रक्रियायाम् उच्यते कार्यकारणयोरनन्यत्वं। सृष्टिप्रक्रियायाः तात्पर्यं सर्वत्र उच्यते। भाष्ये, सूत्रभाष्ये विशेषतया एकस्मिन् अधिकरणे तत् किमुच्यते? विसंवाद। तत् न स्मरामि, तत् अधिकरणनाम न स्मरामि। ब्रह्मसूत्रं कुत्र एल्लो अल्लिट्टिद्दिनप्प दूरे अस्ति। अस्तु, किन्तु एतावत् वक्तुमिच्छामि। तत्र कार्यकारणप्रक्रियायाः तात्पर्यम् तदनन्यत्वमारम्भणशब्दादिभ्यः इति सूत्रं द्वितीय अध्यायस्य प्रथमपादे 14 मन्त्रः, 14 सूत्रं। किन्तु सृष्टौ तात्पर्यं नास्ति, सृष्टिक्रमे तात्पर्यं नास्ति। सर्वमपि सृष्टि ब्रह्मणि अध्यस्तत्वप्रतिपादनमेव। जगत् सर्वं ब्रह्मणि अध्यस्तत्वप्रतिपादनं, ब्रह्मैकमेव सत्यं, जगत् सर्वं नास्ति इति प्रतिपादनायैव सृष्टिप्रक्रिया आनीता इति प्रथमाध्यायस्य 4 अस्ति। पुनरपि तत्र अनेकत्रापि बहुशः सर्वत्र उच्यते भाष्यकारैः सृष्टौ तात्पर्यं नास्ति, सृष्टिप्रक्रिया मात्रं। ते मन्यन्ते व्यावहारिकदृष्ट्या सृष्टिः प्रक्रिया मात्रं न भवति, तत् घटनाक्रमः न तु प्रतिपत्तिक्रमः। प्रतिपत्तिक्रमः इत्युक्ते विचारार्थक्रमः। स क्रमः विचारार्थक्रमः, न तु घटनाक्रमः। It is not a sequence of happening, but it is a sequence for your contemplation. विचारार्थं तावदेव। ते व्याख्यानकाराः मन्यन्ते व्यावहारिकदृष्ट्या घटनाक्रमः, पारमार्थिकदृष्ट्या सृष्टिर्नास्ति। अस्तु नाम, अतएव सृष्टिप्रक्रियायां ब्रह्मणः कारणत्वम् उपदिश्यते। सृष्टिप्रक्रियायां ब्रह्मणः कारणत्वम् उपदिश्यते। तर्हि ऐक्यं कथम् इत्युक्ते उपाधिं परित्यज्य, मायोपाधिं परित्यज्य निर्गुणम् उपदिश्यते पृथक् इति। कार्यकारणप्रक्रियायाः तात्पर्यं नास्ति,
कार्यकारणप्रक्रियायाः लक्ष्यार्थं पृथक् कुर्वन्ति। तत् केन? तत् महावाक्येन तत्पदार्थ यदा त्वं पदार्थः तत्पदार्थेन एकत्वमुच्यते तत् एकत्वस्य अवगमाय मायोपाधिकं सगुणं ब्रह्म अपरं ब्रह्म अपनीय लक्ष्यार्थः निर्गुणं ब्रह्म अवगन्तव्यः। ब्रह्मसूत्रे द्वितीयसूत्रे आदौ प्रथमसूत्रे ब्रह्मजिज्ञासा इति आरभ्य ब्रह्मणः जिज्ञासा इति आरभ्य द्वितीयसूत्रे ब्रह्मस्वरूपं प्रतिपादयति ब्रह्मलक्षणं। किन्तु तत्र ब्रह्मलक्षणं जगत्कारणत्वेन प्रतिपादयति। अत एव व्याख्यानकाराः मन्यन्ते तत्र कारणमेव उच्यते। सृष्टिकर्ता सगुणं ब्रह्म अपरं ब्रह्म मायोपाधिकं ब्रह्मैव उच्यते। तर्हि प्रथमसूत्रे यत् प्रतिज्ञातम् अथातो ब्रह्मजिज्ञासा कस्य ब्रह्मणः जिज्ञासा? अद्वितीयनिर्गुणब्रह्मणः जिज्ञासा, सगुणब्रह्मणः अपरब्रह्मणः जिज्ञासा। कस्य ब्रह्मणः ज्ञानं मोक्षकरं भवति? कस्य निर्गुणब्रह्मणः अद्वितीयब्रह्मणः ज्ञानं मोक्षकरं मोक्षदं भवति अथवा सगुणब्रह्मणः ज्ञानं मोक्षदं भवति? निर्गुणं चेत् तत्र द्वितीयसूत्रे सगुणं ब्रह्म अपरं ब्रह्म कारणं ब्रह्म किमर्थमुच्यते? ते मन्यन्ते कारणं ब्रह्मैव उच्यते किन्तु लक्ष्यार्थेन किन्तु सूत्रे नास्ति लक्ष्यार्थः। सूत्रे सगुणमेव उच्यते। लक्ष्यार्थं केन इति महावाक्येन ज्ञातव्यं। महावाक्येन तत्पदार्थस्य सोपाधिकत्यागः त्वं पदार्थस्य उपाधित्यागः उभयोरेकत्वं गम्यते। महावाक्येन अन्येन वाक्येन पृथक् प्रयत्नेन तत् अद्वितीयं ब्रह्म ज्ञातव्यं। पृथक् प्रयत्नेन ज्ञातव्यं चेत् अत्र द्वितीयमन्त्रेण यथा व्याख्यानकाराः पश्यत्र व्याख्यानकाराः द्वितीयसूत्रेण अपरं ब्रह्म सगुणं ब्रह्म मायोपाधिकं ब्रह्मैव कारणमुच्यते। ब्रह्म कारणत्वेन उपदिश्यते, न तु कार्यकारणरहित अद्वितीयं ब्रह्म। पश्य, कारणं ब्रह्म उपदिश्यते, न तु कार्यकारणरहितम् अद्वितीयं ब्रह्म। एवमुक्ते सति किं नाम तस्य जार्ज् थीबो जर्मन् देशीयः शर्मण्यदेशीयः यो ब्रह्मसूत्रभाष्यं जर्मन् भाषायाम् आदौ अनूदितवान्, तदेव पुनः आङ्ग्लभाषायाम् अनूद्य मैक्स् मुल्लर् इत्यनेन प्रकाशितं। सेक्रेड् बुक्स् आफ् द ईस्ट्, सेक्रेड् सीरीस् आफ् द ईस्ट्, सेक्रेड् बुक्स् आफ् द ईस्ट् इति 20 वा 25 वा ग्रन्थाः प्रकाशिताः। पूर्वकाले ते बहु प्रसिद्धिं गता, अधुनापि प्रसिद्धाः एव सन्ति। तत्र ब्रह्मसूत्रभाष्यम् आदौ जर्मन् भाषायाम् अनूद्य स एव जर्मन् भाषातः पुनः आङ्ग्लभाषायाम् अनूद्य प्रकाशितः। तस्य पीठिकायां स वदति द्वितीयसूत्रे अपरं ब्रह्मैव प्रतिपादितं सगुणं ब्रह्म, अत एव ब्रह्मसूत्राणि रामानुजसिद्धान्तस्य समीपतराणि, अद्वैतस्य अनुकूलानि न भवन्ति। ब्रह्मसूत्राणि विशिष्टाद्वैतस्य अनुकूलानि, अत एव शङ्करात् पूर्वं विशिष्टाद्वैतसम्प्रदायः एव प्रसिद्धः आसीत्। तर्हि शङ्करः अद्वैतं कुतः प्रापत्? केवलनिर्गुणं ब्रह्मैव सत्यमिति तत् उपनिषत्सु नासीत्। उपनिषत्सु शङ्करात् पूर्वं विशिष्टाद्वैतसम्प्रदायः एव अनादिकालादासीत्। बौद्धात् आनीय अद्वैतम् उपनिषत्सु आरोपयत् इति थीबो इत्यस्य अभिप्रायः। तदेव बहुभिरुच्यते अधुनापि। अस्मत् श्रीवैष्णवाः रामानुजानुयायिनः तेपि तथैव मन्यन्ते। बहवो अकाडेमिक् जनाः अपि मन्यन्ते, एवमेव विश्वस्यन्ति। एतत् सर्वं पूर्वमुक्तं किं न? सत्यं मया साक्षादपि पीठिका पठिता। थीबो इत्यस्य साक्षात् पीठिका अपि पठिता, श्रीचरणानामपि कन्नडभाषायां स प्रस्तावः पठितः। तम् अनूद्य तत्र किमपि विस्तरेण ब्रुवन्ति श्रीचरणाः। तत् कन्नडपीठिका आङ्ग्लभाषायाम् मया अनूदितः प्रकाशयितव्यः।
श्रीचरणानां ब्रह्मसूत्रस्य कन्नडपीठिका अनूदितः आङ्ग्लभाषायां स प्रकाशयितव्यः। कदा कुर्वन्ति ते एव जानीयुः। अस्तु नाम, किन्तु तेषां पीठिका अत्युत्तमा, अवश्यं पठनीया। पीठिकाद्वयमस्ति, प्रथमभागस्य पीठिका, द्वितीयभागस्य पीठिका। प्रथमभागस्य पीठिका तु अनूदिता आङ्ग्लवाण्याम्। अस्तु, अत्र अस्य परिहारः कः इत्युक्ते, यथा प्रथमसूत्रे प्रतिज्ञातम् अद्वितीयं ब्रह्म, तदेव अद्वितीयं ब्रह्म द्वितीयसूत्रेऽपि उच्यते, तदैव उभयोः सङ्गतिर्भवति। तदेव उपनिषदेन संवादमपि, उपनिषदेन संवादोऽपि भवति। उपनिषत्तु साक्षात् ब्रह्म अद्वितीयं ब्रह्मैव प्रतिपादयति। मुण्डके पश्य, मुण्डके ब्रह्मोपदिशामि इति आरभ्य अपरं ब्रह्म परं ब्रह्म, अपरा विद्या परा विद्या इति उभयमुक्त्वा ब्रह्मणस्वरूपं नाद्रेश्यं नाग्राह्यम् इत्यादिकं सर्वगुणरहितम् आदौ प्रतिपाद्य, अनन्तरं सृष्टिप्रक्रियाम् उक्त्वा अन्ते गत्वा ब्रह्म पश्चात् ब्रह्म पुरस्तात् ब्रह्म उत्तरतः ब्रह्म दक्षिणतः सर्वं ब्रह्मैव इत्युक्त्वा ब्रह्मविद् ब्रह्मैव भवति इति ब्रूते। पश्य उपक्रमोपसंहारम्। आदौ सर्वगुणरहितं ब्रूते मुण्डक। छान्दोग्यमपि तथैव। सदैव सौम्यतमग्रासि, यत्र यत्र सृष्टिप्रक्रिया अस्ति सर्वत्र एवमेव अस्ति। एतत् सर्वं ब्रह्मसूत्रभाष्येऽपि स्पष्टतया प्रतिपादितं। सृष्टौ तात्पर्यं नास्ति। कार्यकारणभावस्य उत्थापनं यथा तैत्तिरीयभाष्ये कार्यकारणभावस्य तात्पर्यं कार्यकारणयोरनन्यत्वप्रतिपादनाय। कार्यं ब्रह्मणः जातं, ब्रह्मणः कार्यं जातमित्युक्ते ब्रह्मणः कारणत्वप्रतिपादने तात्पर्यं नास्ति। जगत् ब्रह्मणः कार्यम् इत्युक्ते किं भवति तात्पर्यं? सामान्येन जनाः किम् अवगच्छन्ति? ब्रह्मणः सकाशात् जगदुत्पन्नम् इत्युक्ते ब्रह्मकारणं जगत्कार्यम् इति। अत्र ब्रह्मणः कारणत्वं जगतः कार्यत्वम् एतावदेव प्रतिपादने तात्पर्यं नास्ति। कारणत्वमिषय, कारणत्वं तु प्रक्रिया मात्रं। जगति कार्यत्वाध्यारोपः, ब्रह्मणि उभयमपि अध्यारोप एव। कार्यत्वकारणत्वम् अध्यारोप्य उभयोरनन्यत्वम् अद्वितीयत्वप्रतिपादने तात्पर्यम्। जगति कार्यत्वमित्युक्ते कल्पितत्वं। कल्पितत्वात् ब्रह्मणा अनन्यः, ब्रह्मैव एकम् अद्वितीयम् अस्ति इति तत्र भेदं पश्य। व्याख्यानकाराः ब्रह्मणः कारणत्वप्रतिपादने तात्पर्यं तच्च कारणं सगुणम् अपरं ब्रह्म इति मन्यन्ते। इक शङ्करप्रक्रिया अथवा सच्चिदानन्दस्वामिनां प्रक्रियानुगुण्येन कारणत्वप्रतिपादने तात्पर्यं नास्ति। कारणत्वं तु कारणत्वं तु प्रक्रिया मात्रम्। इट् इस् इंटर्मीडियेट् स्टेप्। ब्रह्मणः कारणत्वप्रतिपादनेन कार्यं सर्वं कारणात् अनन्यं भवति इति। यस्मात् जातं ततो अतिरिक्तं न भवति इति। ब्रह्मणः जातम् इत्युक्ते ब्रह्मैव कार्यमपि। ब्रह्मणः कारणं जातम् इत्यस्य इति प्रक्रिया। तस्य तात्पर्यम् अधुनापि कार्यं ब्रह्मैव। यस्मात् जातं तत्स्वरूपं न जहाति इति तात्पर्यम्। आभरणं सुवर्णात् जातम् इत्युक्ते अधुनापि सुवर्णमेव अस्ति। सुवर्णं कारणम्, आभरणं कार्यमिति कार्यकारणप्रतिपादने तात्पर्यं नास्ति। जलं कारणं, जलात् तरङ्गः उत्पन्नः इत्युक्ते तस्य तात्पर्यं तरङ्गो नाम कल्पितः। कल्पितत्वात् तत् जलात् पृथक् नास्ति, जलमेकमेव अद्वितीयम् अस्ति इति। जलस्य अद्वितीयत्व प्रतिपादने तात्पर्यं, न तु जलस्य सम्बन्धरूपकारणप्रतिपादने तात्पर्यं नास्ति। कारणत्वं तु सम्बन्धरूपः, सोपाधिकः। कारणत्वं तु सम्बन्धरूपः, सोपाधिकः। अत्र सोपाधिकब्रह्म सम्बन्धरूपब्रह्म नोच्यते।
कारणत्वमपि अध्यारोपितं, कारणत्वम् अध्यारोप्य जगत् कार्यत्वेन अध्यारोप्यते, उभयोरपि अध्यारोप इव। कारणत्वम् अध्यारोपः कार्यत्वम् अध्यारोपः, तेन एवम् अध्यारोपणेन तात्पर्यं किम् इत्य कार्यकारणयोरनन्यत्वं। तत्र पश्य, सूत्रं पश्य, द्वितीय अध्यायस्य प्रथमपादे 14 सूत्रे तदनन्यत्वम् आरम्भणशब्दादिभ्यः विस्तरेण 13-14 पेजेस् तत्र भाष्यमस्ति। अनन्यत्वप्रतिपादने एव तात्पर्यं, न तु कारणत्वप्रतिपादने, न तु सृष्टिप्रतिपादने। सी कार्यमस्ति इति जगत् कार्यम् इति कार्यत्वं, कार्यत्वे तात्पर्यं नास्ति। कार्यत्वं प्रक्रिया, न तु तात्पर्यं। पश्य, जगत् कार्यम् इति प्रक्रिया, जगत् ब्रह्म कारणम् इति प्रक्रिया, न तु ब्रह्मणः कारणत्वं जगतः कार्यत्वम् इत्येतावदेव प्रतिपादयितुं नेच्छति। तत् प्रक्रिया, ಅದು ಇಂಟರ್ಮೀಡಿಯೇಟ್ ಸ್ಟೆಪ್ಪೇ ಹೊರತು, ದಟ್ ಈಸ್ ಓನ್ಲಿ ಇಂಟರ್ಮೀಡಿಯೇಟ್ ಸ್ಟೆಪ್, ದಟ್ ಈಸ್ ನಾಟ್ ದ ಏಮ್ ಟು ಟೀಚ್. ವ್ಯಾಖ್ಯಾನಕಾರಾः तत् कारणत्वं कार्यत्वम् उपदिश्य अनदर स्टेप पृथक् गृहीत्वा तत् अत्र यत्र कार्यकारणम् उपदिश्यते तत्र नास्ति, अन्यत्र अस्ति। अन्यवाक्येन महावाक्ये तद् एकत्वम् उपदिश्यते, तत् अपरब्रह्म अपनीय ऐक्यं तत्र महावाक्ये उच्यते, अत्र नास्ति इति। तर्हि प्रक्रिया, कार्यकारणप्रक्रिया तात्पर्ये अद्वितीय ब्रह्म तात्पर्ये न पर्यवस्यति, किन्तु केवलं सहकारी भवति। अद्वितीय ब्रह्मणः प्रतिपादनम् अन्येन वाक्येन उच्यते, महावाक्येन इति। महावाक्येन पृथक् वाक्येन उच्यते, कार्यकारणप्रक्रियायां तन्नास्ति। क्वचित् भाष्यस्य, अत्र पश्य, क्वचित् भाष्यस्य व्याख्यानकाले कार्यकारणप्रक्रियायाम् अनन्यत्वम् इति ब्रुवन्ति, किन्तु अनन्तरकालीन वेदान्ते प्रकरणग्रन्थेषु सर्वत्र तदेव वदन्ति। यदा भाष्यपठनम् आनन्दगिरिटीकया समेतं यदा पठन्ति तदा कार्यकारणयोरनन्यत्वाय इति वदन्ति। तर्हि उभयोः विरोधः भवति न किम्? अत्र कार्यकारणं प्रतिपाद्यते, कारणं कारणत्वनिरूपणाय इति वदन्ति। कारणत्वमुच्यते ब्रह्मणः कारणत्वप्रतिपादनाय अपरब्रह्मैव कारणम् इति। अपरब्रह्म कारणं चेत् ऐक्यं न सिद्ध्यति, कार्यकारणयोः अनन्यत्वं कथं सिद्ध्यति? कार्यकारणयोः अनन्यत्वं चेत् किं भवति? कार्यं जगत् सगुणब्रह्मणा अनन्यं भवति, सगुणं ब्रह्मणा अनन्यद् भवति। कार्यं जगत् कारणेन अनन्यं चेत्, कारणेन अनन्यं भवति चेत्, कारणं च सगुणं ब्रह्म अपरं ब्रह्म चेत्, तर्हि कार्यं जगत् केन अनन्यं भवति? कारणं जगत् केन अनन्यद् भवति? सगुणब्रह्मणा अनन्यद् भवति। सगुणब्रह्मणा अनन्यत्वमुच्यते किम्? स तु विशिष्टाद्वैतसिद्धान्तो भवति। अत एव विशिष्टाद्वैतिनो मन्यन्ते अस्मत् प्रक्रिया एव अस्ति, प्रच्छन्नबौद्ध एव शङ्करः, बलात् उपनिषदि अविद्यमानं बाह्यात् वेदबाह्यात् आनीय उपनिषदि आरोपयति इति विशिष्टाद्वैतिनो निन्दन्ति शङ्कराचार्य। अल्लवे निन्दायाः अवकाशो दत्तः इव भाति व्याख्यानकाराणां प्रक्रियायाम्। अन्ततो गत्वा तेऽपि अद्वैतमेव मन्यन्ते, किन्तु प्रक्रियायां भेदः। श्रीचरणानां सर्वत्र न ते द्वैतिनः, व्याख्यानकाराः पञ्चपादिकाकारात् आरभ्य ये पोस्ट शङ्करैट् अर्वाचीनः, शङ्करात् अर्वाचीनाः ये सन्ति, न ते सर्वे द्वैतिनः, सर्वेपि अद्वैतसम्प्रदाये सन्ति, अद्वैतिनः एव। तात्पर्ये अद्वैतमेव अस्ति, प्रक्रियायां भेदो अस्ति। ಅಂದರೆ तत् एकत्व तात्पर्यं 2 स्टेप्स् कुर्वन्ति। प्रयत्नद्वयम्, आदौ कार्यकारणप्रतिपादनं तु यद् व्यावहारिकदृष्ट्या ब्रुवन्ति। व्यावहारिकदृष्ट्या कारणं ब्रह्म कार्यं ब्रह्म उपदिश्य द्वितीयप्रयत्नेन इन् अनदर् स्टेप् तदैक्यं महावाक्येन सिद्ध्यति इति। ಅದಕ್ಕೋಸ್ಕರ ವ್ಯಾಖ್ಯಾನಕಾರರನ್ನು ಅಷ್ಟು ಕಡೆಗಣಿಸಬಾರದು. ವಿ ಶುಡ್ ನಾಟ್ ಅಂಡರ್ಮೈನ್ ಟೂ ಮಚ್ ಅವರ್ ವ್ಯಾಖ್ಯಾನಕಾರಸ್.
That trend also started. Some people who follow Sachidananda Swamiji, they started hating, undermining. Vyakhyanakaras are not so wrong. A few steps are wrong. They go certain round and round come back. That's why I told it is a presentation defect, not tatparya. Ayam tu mama abhiprayah Sri Charanairapi tathaiva pratipaditah. किंतु अस्मदीयाः एव केचित् सच्चिदानन्द स्वामिनाम् अनुयायिनः ते सर्वेपि अज्ञानिनः एव ब्रह्म न जानन्ति एव आगामि जन्मनि वा जानीयुः किन्तु अस्मिन् जन्मनि ते अज्ञानिनः एव इति एवं प्रकटयन्ति सर्वानपि व्याख्यानकारान् व्याख्यानकारस्य पठितॄन् अनुयायिनः सर्वानपि अज्ञानिनः एव इति प्रकटयन्ति तथैव निश्चिन्वन्ति प्रक्रियायां दोषः अस्ति बिकास् प्रक्रिया गिव्स् रूम् टु मेनी अब्जेक्षन्स् एण्ड् डौट्स् अल्ल प्रक्रिया तेषां प्रक्रिया आक्षेपाय सन्देहाय अवकाशं ददाति तेषां प्रक्रिया अत एव प्रक्रियायामेव दोषं पश्यामः अत्र एते सर्वेपि दोषाः सन्ति द्वितीयसूत्रं प्रथमसूत्रस्य अननुगुणं भवति प्रथमसूत्रे द्वितीयसूत्रे विसंवादो भवति संवादो नास्ति संवाद टैलिंग इल्ल विसंवादः वैरुध्यमस्ति सर्वत्र उपनिषत्सु कार्यकारणयोर अनन्यत्वम् उच्यते तस्यापि विसंवादो अस्ति ब्रह्मसूत्रे तत् द्वितीयपादस्य द्वितीय अध्यायस्य प्रथमपादे तत् अनन्यत्वम् आरम्भण शब्दादिभ्यः इति सूत्रं 14 सूत्रं तेनापि विरोधो भवति किं कार्यम् एवं भाष्यपठनकाले यदा भाष्यवाक्यं पठन्ति एवं पठन्ति तथैव अक्षरार्थं गृहीत्वा पठन्ति सत्यं कार्यकारणस्य तात्पर्यम् ऐक्यप्रतिपादने अस्ति इति पुनः कारणं तु सगुणब्रह्मैव इति वदन्ति अहो विरोधो नास्ति किम् कार्यकारणप्रक्रियायाः तात्पर्यम् ऐक्यमिति अद्वैतमिति पुनः ब्रुवन्ति कारणं तु सगुणब्रह्मैव अपरब्रह्मैव इति तदा चेत् ऐक्यं कथं भवति सगुणब्रह्मण ऐक्यं किमिति न तत् लक्षार्थेन निर्गुणब्रह्म ज्ञातव्यम् इति वदन्ति लक्षार्थेन इति कुत्र अस्ति भाष्ये अस्ति किम् आदौ सगुणब्रह्मण अनन्यत्वम् उक्त्वा कार्यस्य जगतः सगुणब्रह्मण एकत्वम् उक्त्वा अनन्तरं लक्षार्थेन निर्गुणब्रह्म इति ज्ञातव्यम् इति अनन्यत्वं तु सगुणब्रह्मणैव उक्तं ते तैः व्याख्यानकारैः अनन्यत्वं तु सगुणब्रह्मण इव उक्तं सगुणब्रह्मण अनन्यत्वम् उक्ता पुनः निर्गुणब्रह्म कुत आयातम् इत्युक्ते द्वितीयेन प्रयत्नेन वाक्यान्तरेण बै अनदर् वाक्या यु अण्डर्स्टाण्ड् इट् लक्षार्थम् इति लक्षार्थं तत्र नोक्तमेव ते मन्यन्ते ओ अत्र भाष्यकारैर्नोक्तं व्याख्यानकारैर् टीकायाम् उक्तं टीकासाहाय्येन भाष्यकारेण अनुक्तमपि तत् द्वितीयप्रयत्नम् अनदर् स्टेप् वी हेव् टु आड् टु इट् द्वितीयप्रयत्नं भाष्यकारैः यद्यपि नोक्तं तत् व्याख्यानकारैरुक्तमिति तद्वितीयप्रयत्नं तत्र संयोज्य तथा अद्वितीयं ब्रह्म अवगन्तव्यम् अन्ततो गत्वा अद्वैतमेव आयाति तत्र न सन्देहः किन्तु प्रक्रियायां सेकेण्ड् स्टेप् तत्र भाष्येन उक्तम् उपनिषदपि नोक्तं ते पृथक् प्रयत्नम् आनीय तत्र संयोजयन्ति तेन कार्यकारणभावस्य प्रक्रियायां सगुणब्रह्मणि एव सगुणब्रह्मपरत्वेन सगुणब्रह्मण अनन्यत्वं सगुणब्रह्मपरत्वेन प्रतिपादयन्ति इदु भाष्यानुगुण्येन सच्चिदानन्देन्द्र स्वामिनः तत्र कारणत्वं नोच्यते जन्माद्यस्य यतः इति द्वितीयसूत्रं तत्र टैम् आयितर हेळप्प एक निमेष अस्ति 1 मिनिट् देर् सो तत्र सगुणब्रह्मण एकत्वं नोच्यते कारणत्वं तु इंटर्मीडियेट् स्टेप् कारणत्वमूलकम् अद्वितीयं ब्रह्मैव उच्यते कुतः कार्यं ब्रह्मणा सह अनन्यं ब्रह्म अद्वितीयं ब्रह्मैव उच्यते कारणं किमित्युक्ते अन्यस्य कारणनिषेधाय ब्रह्म कारणम् उच्यते
ಬ್ರಹ್ಮ ವಿಹಾಯ ಅನ್ಯತ್ ಕಾರಣಂ ಭವಿತುಂ ನ ಶಕ್ನೋತಿ. ಬ್ರಹ್ಮಣಿ ಕಾರಣತ್ವಂ ಅಧ್ಯಾರೋಪಿತಂ. ಕುತ ಇತ್ಯುಕ್ತೆ ಬ್ರಹ್ಮ ವಿಹಾಯ ಅನ್ಯಸ್ಯ ಕಾರಣಸ್ಯ ಅಪವಾದನಾಯ ಬ್ರಹ್ಮಣಿ ಕಾರಣತ್ವಂ ಅಧ್ಯಾರೋಪ್ಯತೆ. ಬ್ರಹ್ಮಣಿ ಕಾರಣತ್ವಂ ಅಧ್ಯಾರೋಪ್ಯತೆ ಅನ್ಯಸ್ಯ ಕಾರಣಸ್ಯ ಅಪವಾದಾಯ ಅನ್ಯತ್ ಬ್ರಹ್ಮ ವಿಹಾಯ ನಾನ್ಯತ್ ಕಿಂಚಿದಪಿ ಕಾರಣಂ ಭವಿತುಮರ್ಹತಿ ಸರ್ವಸ್ಯ ಜಗತಃ. ಅತಯೇವ ಬ್ರಹ್ಮಣಃ ಕಾರಣತ್ವ ಮಿಷಯ ಎಕ್ಸ್ಕ್ಯೂಸ್ ಥ್ರೂ ದ ಎಕ್ಸ್ಕ್ಯೂಸ್ ಆಫ್ ಬ್ರಹ್ಮಣಃ ಕಾರಣತ್ವಂ ಥ್ರೂ ದ ಪ್ರಿಟೆಕ್ಸ್ಟ್ ಆಫ್ ಬ್ರಹ್ಮಣಃ ಕಾರಣತ್ವಂ ಬ್ರಹ್ಮೈವ ಸಾಕ್ಷಾದುಚ್ಯತೆ ಅದ್ವಿತೀಯಂ ಬ್ರಹ್ಮ. ತೇನ ಅನನ್ಯಂ ಕಾರಣಂ ಕಾರ್ಯಾತ್ ಅನನ್ಯಂ ನ ಭವತಿ ಇತಿ. ಅದಕ್ಕೋಸ್ಕರ ಇದು ತಂದಿದ್ದೆ. ಅದಕ್ಕೋಸ್ಕರ ಇಲ್ಲಿ ಅವ್ಯಾಕೃತಮಿತ್ಯುಕ್ತೆ ಅವ್ಯಾಕೃತ ಶಬ್ದೇನ ಬ್ರಹ್ಮೈವ ಉಚ್ಯತೆ. ಬ್ರಹ್ಮೈವ ವಿವಕ್ಷಿತಂ ಇತಿ ಭಾಷ್ಯಕಾರಾಣಾಂ ಅಭಿಪ್ರಾಯ. ಅತ್ರ ಪಶ್ಯ ಬೃಹದಾರಣ್ಯಕ ಭಾಷ್ಯೆ ಪ್ರಸ್ತುತ ಪ್ರಸಂಗೆ ಪರಸ್ಯಾಪಿ ಆತ್ಮನಃ ಅವ್ಯಾಕೃತ ಜಗದಾತ್ಮತ್ವೇನ ವಿವಕ್ಷಿತತ್ವಾತ್. ಸಿ ಪರಂ ಬ್ರಹ್ಮೈವ ಅವ್ಯಾಕೃತ ನಾಮ್ನಾ ಉಚ್ಯತೆ. ಅವ್ಯಾಕೃತ ನಾಮ್ನಃ ವಿವಕ್ಷಾದ್ವಯಮಸ್ತಿ. ಅನಂತರ ವಾಕ್ಯೇನ ಉಚ್ಯತೆ. ಅತ್ರ ಪಶ್ಯ ಆಕ್ಷಿಪ್ತ ನಿಯಂತೃಕರ್ತೃಕ್ರಿಯಾ ನಿಮಿತ್ತಂ ಹಿ ಜಗತ್ ಅವ್ಯಾಕೃತಂ ವ್ಯಾಕೃತೆ ಇತ್ಯವೋಚಾಮ. ಇದಂ ಶಬ್ದ ಸಾಮಾನಾಧಿಕರಣ್ಯಾಚ್ಚ ಅವ್ಯಾಕೃತ ಶಬ್ದಸ್ಯ. ಅವ್ಯಾಕೃತ ಶಬ್ದಂ ತತ್ರ ತದ್ದೀದಂ ಅವ್ಯಾಕೃತಮಾसीत्. ತದ್ ಹಿ ಇದಂ ತತ್ ಇದಂ ತತ್ ಶಬ್ದಃ ಅವ್ಯಾಕೃತವಾಚಕಸ್ತತ್ ಶಬ್ದಃ ಇದಂ ಶಬ್ದೇನ ಸಮಾನಾಧಿಕರಣ್ಯಂ ಪ್ರಾಪ್ನೋತಿ. ಸಮಾನಾಧಿಕರಣೆ ಪ್ರಯುಕ್ತಃ ಇತ್ಯುಕ್ತೆ ಇದಂ ಶಬ್ದ ಸಮಾನ ಭಾಷ್ಯಂ ವಾಕ್ಯಂ ಪಠಾಮಿ. ಇದಂ ಶಬ್ದ ಸಮಾನಾಧಿಕರಣ್ಯಾಚ್ಚ ಅವ್ಯಾಕೃತ ಶಬ್ದಸ್ಯ. ದೇರ್ಫೋರ್ ಅವ್ಯಾಕೃತ ಶಬ್ದಸ್ಯ ವಿವಕ್ಷಾ ಅವ್ಯಾಕೃತೆ ಅಸ್ತಿ ಬ್ರಹ್ಮಣಿ ಅಪ್ಯಸ್ತಿ. ಅಂದರೆ ಅವ್ಯಾಕೃತ ಶಬ್ದಸ್ಯ ವಿವಕ್ಷಾದ್ವಯಮಸ್ತಿ ಇತ್ಯೇವ ತಾತ್ಪರ್ಯ. ಅವ್ಯಾಕೃತ ಶಬ್ದಸ್ಯ ವಿವಕ್ಷಾದ್ವಯಮಸ್ತಿ. ಅವ್ಯಾಕೃತಮಸ್ತಿ ಬ್ರಹ್ಮಾಪಿ ಅಸ್ತಿ. ಇದು ಈ ಪ್ಯಾರಾಗ್ರಾಫ್ನಲ್ಲಿ ಭಾಷ್ಯದಲ್ಲಿ ಹೇಳಲಿದ್ದಾರೆ. ಇದು ಸ್ವಲ್ಪ ಟೈಮ್ ಆಯಿತಪ್ಪ, ನಾಳೆ ಹೇಳೋಣ. ನಾಳೆ ಇರುವುದಿಲ್ಲ ಅಲ್ಲವೇ? ಟುಮಾರೋ ಮಾರ್ನಿಂಗ್. ಹಲೋ, ಟುಮಾರೋ ಈವ್ನಿಂಗು ಕರಿಷ್ಯಾಮ. ಅಸ್ತು. ಓಕೆ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ.